ओम श्रीगुरुभ्यो नमः। हरि ओम्। प्राक्कक्षायां धात्वर्थस्य साधुत्वार्थप्रयोग्ययोग्यस्थलानि दृष्टानि। इदानीम् एककर्मकत्वविचारः। एककर्मकत्वञ्च नैककर्मत्वकत्वम् एककर्मत्व आश्रयकत्वं वा इति। इदं न भवति। एककर्मकत्वं नाम किम् इति परिष्कर्तव्यं। तदर्थञ्च अग्रे उच्यते एकबोधविषये कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्मवत्वम् इत्यग्रे उच्यते। ततः पूर्वं किं किं न इति आदौ निरूप्यते। एककर्मत्वकत्वम् इति तु नार्थः। एककर्मकत्वं नाम एककर्मत्वकत्वम् इति तु नार्थः। अथवा एककर्मत्वाश्रयकत्वम् इति वा नार्थः। कः भेदः इति चेत् एकं कर्मत्वं यस्य तद् एककर्मत्वकं भवति। तत् एककर्मत्वकम् इत्येवम्। एकमेव कर्मत्वम् इत्यर्थः। कर्मत्वमेकं। कर्मत्वाश्रयीभूताः अनेके भवेयुर्नाम तथापि कर्मत्वं तु एकमेव इति यदि उच्यते तर्हि एककर्मत्वकत्वम् इत्येवं भवति। एकं कर्मत्वं यस्य येषां वा तत् एककर्मत्वकम् एककर्मत्वकानि इत्येवम् इति। इदमपि एककर्मकत्वस्य परिष्कारः न भवति। किमर्थमिति चेत् उभयोः दोषः अग्रे उच्यते, युगपदुच्यते। एककर्मत्वाश्रयकत्वम् इत्यपि न। अत्र किमस्ति इति चेत् एकः कर्मत्वाश्रयः इत्येवम्। एकः कर्मत्वाश्रयः अभिप्रेत्य एककर्मत्वाश्रयकत्वम् अत्र स्वार्थे नाम आश्रयः पुनः यस्यां भावना कर्मत्वाश्रयः एकः। कर्मत्वाश्रयी एकः एव यदि कर्मत्वाश्रयीभूतः अस्ति तर्हि तत्र एककर्मत्वाश्रयकत्वरूपम् एककर्मकत्वं वक्तुं शक्यते। वैलक्षण्यम् एतावदेव यत् प्रथमतः कर्मत्वम् एकं, द्वितीयस्थले कर्मत्वाश्रयः एकः इति। इदम् एककर्मकत्वस्य परिष्कारः न भवति। अयं परिष्कारः न भवितुमर्हति। किमर्थम्? सर्वेभ्यो दर्शपूर्णमासौ घटमानयेति न घटान् आनय इत्यादौ तदनापत्तेः। तत्र एककर्मत्वकत्वम् इत्यदि उच्यते सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले दोषो भवति। अत्र कर्मत्वम् एकमपेक्षते परन्तु सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले एकं कर्मत्वं नास्ति, अनेकानि कर्मत्वानि वर्तन्ते। तदेव अत्र पुत्रादिवृत्तिकर्मत्वानाम् अनेकत्वात् इत्यग्रे उच्यते। अत्र सर्वशब्दस्य बुद्धिस्थविशेष नाम तादृश बुद्धिस्थविशेषः इत्याद्यपेक्षया तत्तद् घटत्वावच्छिन्न पटत्वावच्छिन्नानां प्रत्येकं तत्तद्रूपेणैव बोधकत्वमस्ति सर्वशब्दस्य। तद्वदत्र कामनाविषयीभूताः ये वर्तन्ते पुत्रपश्वादिनः तेषां पुत्रत्वेन पुत्रः पशुत्वेन पशुः इत्येवं रूपेणैव सर्वशब्देन बुध्यते इति तु व्युत्पत्तिसिद्धमस्ति। अतः अत्र इदानीं सर्वेभ्यः दर्शपूर्णमासौ इत्यनेन पुत्रत्वपशुत्वादिरूप उद्देश्यतावच्छेदकभेदेन तत्तत् कर्मत्वानामपि भेदः अस्ति। अतः एकमेव कर्मत्वम् इति नास्ति, अनेकानि कर्मत्वानि वर्तन्ते इत्येवमस्ति स्थितिः। अतः एकमेव कर्मत्वं यस्याः भावनायाः वर्तते इत्यदि उच्यते सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले एकस्य कर्मत्वस्य अभावात् असत्वात् एककर्मत्वकत्वरूपम् एककर्मकत्वं तत्र नास्ति इति कृत्वा वाक्यभेदः स्यात्। एककर्मकत्वभङ्गप्रसङ्गवाक्यभेदः अत्र स्यात्। तथा तु नेष्यते। अतः एककर्मत्वकत्वरूपम् एककर्मकत्वं न वक्तव्यं। तद् अत्र किं भवति अव्याप्तं भवति इत्यभिप्रायः। अत्र तावत् एककर्मकत्वभङ्गः नास्ति। लोकानुरोधेन एककर्मकत्वभङ्गः अत्र नास्ति सर्वेभ्यो दर्शपूर्णमासौ इत्यादिषु स्थलेषु। परन्तु परिष्कृतरूपम् इति स्वीक्रियते अत्र समन्वयो न भवति इति कृत्वा व्याप्तिः स्यात्, एककर्मकत्वभङ्गः अत्र स्यात्, वाक्यभेदश्च आपद्येत इत्येवम् अस्ति। अतः अयं परिष्कारः नियुज्यते। अस्तु एकः कर्मत्वाश्रयः एकः इति यदि उच्यते तदपि न घटते। किमर्थं? यद्यपि सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले कर्मत्वाश्रये
तत्र कर्मत्वानि अनेकानि स्युः। परन्तु कर्मत्वाश्रयः पुत्रः एकः। अनन्तरं तत्तत् कर्मत्वाश्रयः पुत्रः एकः एकः इत्यादि स्वीक्रियते। तर्हि कदाचित् वारणं तत्र भवितुमर्हति। एकः कर्मत्वाश्रयः एकः अपेक्षते इत्यदि उच्यते। तर्हि घटान् आनय इत्यादौ तदनापत्तेः। यद्यपि तत्र कर्मत्वम् अनेकमस्ति चेत् तत्तदाश्रयः अपि अनेके भवन्त्येव, तथापि तत्तत् कर्मत्वाश्रयः एकः एकः एव भवति। पुत्रसम्बन्धिकर्मत्वाश्रयः एकः, पशुसम्बन्धिकर्मत्वाश्रयः एकः इत्येवं स्वीकृत्य कर्मत्वाश्रयः एकः इत्येवं यदि उच्यते, कथञ्चित् वारणं कर्तुं शक्यते चेदपि घटान् आनय इत्यादौ न सम्भवति। किमर्थं? तत्र घटत्वावच्छिन्ना कर्मता एका एव, परन्तु बहुवचनमस्ति इति कृत्वा कर्मत्वाश्रीभूताः घटाः अनेके वर्तन्ते। अतः एकः कर्मत्वाश्रीभूतः एकः इति तु न घटते, अनेके कर्मत्वाश्रीभूताः वर्तन्ते इति कृत्वा अत्र एककर्मकत्वभङ्गः स्यात्। एककर्मत्वाश्रयकर्तृरूपम् एककर्मकत्वं नास्ति। घटानानि इत्यत्रापि वाक्यभेदः स्यात्, तत्तु नेष्यते। अतः एककर्मत्वाश्रयकत्वरूपम् एककर्मकत्वमपि न ग्राह्यम् इत्यभिप्रायः। इत्यादौ तदनापत्तेः तत्र आदिशब्देन पटानानय इत्याद्यपि स्वीकर्तुं शक्यते। किमर्थम् एवं परिष्कारः नेष्यते इत्यत्र हेतुः उच्यते। तत्र पुत्रादिवृत्तिकर्मत्वानां कर्मत्वाश्रयघटादीनां वा अनेकत्वात्। पुत्रादिवृत्तिकर्मत्वानां घटादीनां वा अनेकत्वात्। तत्र प्रथमस्थले सर्वेभ्यो दर्शपूर्णमासु इत्यस्मिन् स्थले पुत्रादिवृत्तिकर्मत्वानाम् अनेकत्वमस्ति। अतः एककर्मत्वकर्तृरूपम् एककर्मकत्वं न भवति। कर्मत्वानाम् अनेकत्वात् प्रथमपरिष्कारे एकं कर्मत्वम् अपेक्षते, तत्तु अत्र न घटते इति एकं। द्वितीयम्, अनन्तरं घटादीनां यदि एककर्मत्वाश्रयकत्वम् उच्यते, अत्र घटानानय इत्यस्मिन् स्थले कर्मत्वाश्रयभूताः घटादयः अनेके वर्तन्ते इति कृत्वा द्वितीयपरिष्काराङ्गीकारे घटानानय इत्यस्मिन् स्थले न घटते इत्येवं रीत्या अनुपपत्तिः अस्त्येव। अतः उक्तः परिष्कारः अत्र न ग्राह्यः इत्येव अभिप्रायः अस्ति। उक्तपरिष्कारस्वीकारे तत्र दोषो भवति इत्येवं। तर्हि एवं वदामः, एककर्मत्वावच्छेदककत्वम् इदं भवतु, एककर्मत्व अवच्छेदककत्वम् इदमपि नाप्येककर्मत्वावच्छेदककत्वम्। सर्वेभ्यो अर्थः कः? कर्मत्वावच्छेदकः एकः अपेक्षते। पूर्वं कर्मत्वम् एकम् अपेक्षते इति प्रथमः परिष्कारः, कर्मत्वाश्रयः एकः अपेक्षते इति द्वितीयः परिष्कारः, तृतीयः तावत् कर्मत्वावच्छेदकः धर्मः एकः अपेक्षते इत्येवम्। एकः कर्मत्वावच्छेदकः धर्मः इत्येवम्। तत्र पूर्वोक्तस्थले एव यद्यपि घटान् आनय इत्यस्मिन् स्थले दोषः वार्यते। किमर्थं? कर्मत्व आश्रीभूताः घटाः अनेके भवन्ति चेदपि कर्मत्वावच्छेदकं घटत्वम् एकमेव, जातिः एका एव जातिः, सर्वघटवृत्तिकर्मत्व अवच्छेदिका भवति इति कृत्वा कर्मत्वावच्छेदकम् एकमेव अस्ति, जातिरूपघटत्वम् एकमेव अस्ति इति कृत्वा तत्र घटानानय इत्यस्मिन् स्थले एककर्मकत्वम् उपपादयितुं शक्यते चेदपि अन्यस्मिन् स्थले दोषः वर्तते। सर्वेभ्यो मासौ इत्यादौ व्रीहीन् प्रोक्षति इत्यादौ च तदनापत्तेः। सर्वेभ्यः दर्शपूर्णमासौ इत्यस्मिन् स्थले किं भवति? तत्र अव्याप्तिरस्ति। एतादृश एककर्मकत्वं वक्तुं न शक्यते। किमर्थम् इति अग्रे उच्यते। एवञ्च व्रीहीन् प्रोक्षति इत्यस्मिन्नपि स्थले एककर्मकत्वं वक्तुम् कर्मत्वावच्छेदकं तत्र न वर्तते इति कृत्वा अत्रापि दोषः भवत्येव। किमर्थं सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले वक्तुं न शक्यते? तत्र पुत्रत्वपशुत्वादीनां तत्तदपूर्वसाधनत्वानाञ्च
कर्मतावच्छेदकानां भेदात् इति। तत्र सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले कर्मता अनेकानि कर्मत्वानि वर्तन्ते इति पूर्वं निरूपितं। पुत्रादिवृत्तिकर्मत्वानां भेदः अस्ति। तस्मात् तत्तत् कर्मतावच्छेदकपुत्रत्वपशुत्वादयः धर्माः अनेके वर्तन्ते। अतः एकः कर्मत्वावच्छेदकधर्मो नास्ति इति कृत्वा अत्र पुनः सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले पुनः एककर्मकत्वभङ्गः स्यात् इति। तत्र पुत्रत्वपशुत्वादीनाम् अवच्छेदकानां भेदः अस्ति इति कृत्वा व्रीहीन् प्रोक्षति इत्यस्मिन् स्थले किमर्थं व्रीहीन् प्रोक्षति इति द्वितीयम् उदाहरणम् उक्तम् इति चेत् सर्वेभ्यो दर्शपूर्णमासाः इत्यस्मिन् स्थले कदाचित् तत्र सर्वशब्देन पूर्वं एकैकस्मै कामाय अन्ये यज्ञक्रतवः आह्रियन्ते सर्वेभ्यो दर्शपूर्णमासौ इत्येवं वर्तते इति कृत्वा इच्छाविषयत्वमेव कामनाविषयत्वमेव अवच्छेदकम् इति कदाचित् स्वीकर्तुं शक्यते। तत्र वस्तुतः कामनाविषयत्वं सर्वशब्दः अस्ति। अतः तत्र घटत्वेन घटः पटत्वेन पटः इत्येवं यथा बुध्यते इत्येव वक्तव्यं भवति सर्वशब्दस्वारस्यात् सर्वशब्द शक्तिस्वारस्यात् तत्पदशक्तिमहिम्ना च एवमेव तत्र भवति यद्यपि तथापि कथञ्चित् तत्र पूर्वं कामाय आह्रियन्ते इत्युक्तत्वात् किमुच्यते इच्छाविषयत्वमेव यत् शक्यतावच्छेदकतावच्छेदकम् इच्छाविषयत्वं पुत्रत्वपशुत्वादीनाम् अनुगमकम् इच्छाविषयतावच्छेदकत्वमिति इच्छाविषयतावच्छेदकत्वमिति तत् त्यक्त्वा इच्छाविषयत्वमेव अत्र सर्वेभ्यो दर्शपूर्णमासु इत्यस्मिन् स्थले स्वीकर्तुं शक्यते। किम् उद्देशतावच्छेदकत्वेन स्वीकर्तुं शक्यते इति यदि उच्यते वस्तुतः एवं न स्वीक्रियते तथापि अग्रे अवतरणिका देया इति कृत्वा एवम् उच्यते इति यदि न स्वीक्रियते तर्हि व्रीहीन् प्रोक्षति इत्यस्मिन् स्थले पुनः शमः सर्वेभ्यो दर्शपूर्णमासु इत्यत्र कथञ्चित् युष्माभिः वारयितुं शक्यते चेदपि व्रीहीन् प्रोक्षति इत्यादौ तदनापत्तेः तत्र पुनः शमः अस्ति। कर्मत्वावच्छेदकः एकः धर्मः नास्ति। सर्वेभ्यो दर्शपूर्णमासौ इत्यत्र इच्छाविषयत्वम् इति कथञ्चित् एकः धर्मः सम्पादितः अतः तत्र दोषः वारितः चेदपि व्रीहीन् प्रोक्षति इत्यादौ तथा एकः कर्मतावच्छेदकः धर्मः नोपलभ्यते। किमर्थं तत्तदपूर्वसाधनत्वानाञ्च कर्मतावच्छेदकानां भेदात् तत्र व्रीहीन् प्रोक्षति इत्यत्र व्रीहिनिष्ठा कर्मता तत्र कर्मतावच्छेदकः धर्मः कः इति चेत् तत्तदपूर्वसाधनत्वमेव। तत्तपूर्वसाधनत्वम् इत्यस्य कः अर्थः यत्र यस्य यागे यस्मिन् यागे व्रीहिः तत्र उपयुज्यते व्रीहिसम्बन्धिपुरोडाशः उपयुज्यते तत् सः सर्वोऽपि यागः अत्र वक्तव्यः। केषु केषु यागेषु व्रीहिसम्बन्धि द्रव्यं तत्र हविष्त्वेन वर्तते इति चेत् आग्नेययागे अग्निशोमीययागे ऐन्द्राग्नयागे च तत्र व्रीहिसम्बन्धः अस्ति व्रीहिसम्बन्धिपुरोडाशः हविष्त्वेन स्वीक्रियते इत्यस्ति स्थितिः। तर्हि आग्नेय अग्निशोमीय ऐन्द्राग्नयागसम्बन्धि तत्तद् यागसम्बन्धीनि यानि तत्तदपूर्वाणि वर्तन्ते उत्पत्त्यपूर्वाणि वर्तन्ते तादृश उत्पत्त्यपूर्वसाधनत्वं भिन्नं भिन्नं यतोहि तत्र पूर्वप्रविष्टं यद् अपूर्वम् उत्पत्तिपूर्वं तद् भिन्नमस्ति इति कृत्वा तत्तदपूर्वसाधनत्वमपि भिन्नं भिन्नं भवति इति। अतः इदं सर्वमपि तत्र कर्मतावच्छेदकोक्षप्रविष्टमस्ति इति कृत्वा एकः धर्मः कर्मत्वावच्छेदको नास्ति। आग्नेय उत्पत्त्यपूर्वसाधनत्वमन्यत् अग्निशोमीय उत्पत्त्यपूर्वसाधनत्वमन्यत् ऐन्द्राग्न उत्पत्त्यपूर्वसाधनत्वमन्यत् इति एते त्रयः धर्माः व्रीहिनिष्ठ कर्मतायाः अवच्छेदकधर्माः भवन्ति इति कृत्वा एकः कर्मत्वावच्छेदकधर्मः इति तु न घटते इति अत्र किं भवति अनुपपत्तिरस्ति नाम किम् अव्याप्तिर्भवति। एककर्मकत्वभङ्गः स्यात् व्रीहीन् प्रोक्षति इत्यस्मिन् स्थले एककर्मकत्वभङ्गः स्यात्। अतः एकमेव कर्मत्वम् इत्यपि न कर्मत्वाश्रयः एकः इत्यपि न कर्मत्वावच्छेदकः एकः इत्यपि वक्तुं न शक्यते एवम् अस्ति स्थितिः। तर्हि किं वक्तव्यम् इति चेत् किन्तु एकबोधविषय कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्मवत्वम् इत्युक्तं कौस्तुभे। अतः परिष्कारः उच्यते एकबोधविषय कर्मत्वपर्याप्त्यधिकरणतावच्छेदकः यः धर्मः एकबोधविषयः यः कर्मत्वपर्याप्त्यधिकरणतावच्छेदकः धर्मः तादृशधर्मवत्वं
एव किं भवति अत्र एककर्मकत्वं भवति इत्येवं। नाम कर्मत्व द्वितीयादिविभक्त्या उपस्थाप्यमानं यत् कर्मत्वं तादृशकर्मत्वपर्याप्त्यधिकरणतावच्छेदकः यः धर्मः कर्मत्वस्य या पर्याप्तिः तादृशपर्याप्त्यधिकरणतावच्छेदकः धर्मः यः अस्ति सः एकबोधविषयः अस्ति चेदलम् इत्येवम्। अतः एकबोधविषय कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्मवत्वम् इत्येवं रूपेण एककर्मकत्वस्य तत्र किं कर्तुं शक्यते परिष्कारः कर्तुं शक्यते इत्येवं कौस्तुभे तत्र निरूपितम्। निरुक्तस्थलेषु च सर्वत्र कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्माणाम् एकेन पदेन एकस्यैव समूहालम्बनात्मकस्य बोधस्य जननात् एककर्मकत्वोपपत्तिः। निरुक्त इदानीं सर्वेषु स्थलेषु दोषो नास्ति पूर्वोक्तेषु सर्वेषु स्थलेषु इति वक्तव्यम्। सर्वेभ्यो दर्शपूर्णमासो इति प्रथमतः स्वीक्रियते चेत् अत्र सर्वेभ्यो सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले सर्वशब्देन तत्र पुत्रत्वावच्छिन्नः पुत्रः पशुत्वावच्छिन्नः पशुः इत्येवं सर्वं बुध्यते चेदपि तत्र कर्मत्वं भिन्नं भिन्नं पुत्रनिष्ठं कर्मत्वम् अन्यत् पशुनिष्ठं कर्मत्वम् अन्यत् चेदपि तादृशकर्मत्वपर्याप्त्यधिकरणतावच्छेदकः धर्मः साहित्यं भवति। यद्यपि साहित्यम् अविवक्षितं तथापि तत्र साहित्यम् इति कर्मत्वपर्याप्त्यधिकरणतावच्छेदकः धर्मः भवति साहित्यं। तच्च साहित्यं सर्वपदजन्यबोधविषयः एकपदजन्यबोधविषयः अस्ति एकबोधविषयः अस्ति इति कृत्वा एकपद इति न एकबोधविषयः वर्तते। अतः कर्मत्वपर्याप्त्यधिकरणतावच्छेदकः धर्मः साहित्यं तत्साहित्यम् एकबोधविषयः सर्वपदजन्यबोधविषयः वर्तते इति कृत्वा तादृशधर्मवत्वं परम्परया भावनायां वर्तते इति कृत्वा सर्वेभ्यो दर्शपूर्णमासौ इत्यत्र विद्यमानायाः भावनायाः एककर्मकत्वं वक्तुं शक्यते एवम्। घटान् आनयत्यत्रापि तथा यद्यपि तत्र कर्मत्वाश्रीभूताः घटाः अनेके सन्ति चेदपि कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्मः बहुत्वम् इति सः घटान् इति एकपदजन्यबोधविषयः वर्तते। एकपदजन्य इति न एकबोधविषयः अस्ति बहुत्वमिति एकबोधविषयः अस्ति इति कृत्वा तादृशबहुत्व कर्मत्वपर्याप्त्यधिकरणतावच्छेदकः धर्मः बहुत्वं सः एकबोधविषयः वर्तते तादृशधर्मवत्वं भावनायां परम्परासम्बन्धेन अस्ति इति कृत्वा अत्रत्यभावनायाः अपि घटान् आनयत्यत्र भावनायाः अपि एककर्मकत्वं वक्तुं शक्यते। अनन्तरं व्रीहीन् प्रोक्षति इत्यस्मिन् स्थलेपि यद्यपि कर्मत्वावच्छेदकधर्माः भिन्नाः स्युर्नाम तथापि कर्मत्वपर्याप्त्यधिकरणतावच्छेदकं अधिकरणं भवति व्रीहयः अधिकरणानि भवन्ति व्रीहयः तादृशपर्याप्त्यधिकरणता पर्याप्त्यधिकरणतावच्छेदकधर्मः बहुत्वमिति तत् एकबोधविषयः वर्तते। किमर्थं तत्र द्वितीयाविभक्त्या बहुत्वं बुध्यते तादृशद्वितीयाविभक्ति जन्यबोधविषयः एकबोधविषयः वर्तते इति कृत्वा तत्र वारणं कर्तुं शक्यते इति एककर्मकत्वं वक्तुं शक्यते वारणं नाम एककर्मकत्वभङ्गस्य वारणं कर्तुं शक्यते नाम एककर्मकत्वं सुलभतया उपपादयितुं शक्यते। अतः निरुक्तस्थलेषु च सर्वत्र सर्वेभ्यो दर्शपूर्णमासौ घटानानय व्रीहीन् प्रोक्षते इत्यादिषु सर्वेषु स्थलेषु कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्माः ये वर्तन्ते ते एकेन पदेन एकस्यैव समूहालम्बनात्मकस्य बोधस्य जननात् एककर्मकत्वोपपत्तिः उपादयितुं शक्यते। एकेन पदेन नाम अत्र सर्वशब्देन समूहालम्बनात्मकबोधः इति किमर्थम् उक्तमिति चेत् सर्वशब्देन पुत्रत्वविच्छिन्नः पुत्रः पशुत्वावच्छिन्नः पशुः इत्येतेषाम् अनेकेषां बोधः भवति तत्र साहित्यमपि बुध्यते इत्येवम् तच्च समूहालम्बनात्मकतया बुध्यते इति कृत्वा तदादाय अत्र एककर्मकत्व कर्तुं शक्यते इत्येवं तत्र मूले विचारः दृष्टः। व्याख्याने ननु भावनायाः एककर्मकत्वनियमः न घटते एककर्मकत्वस्यैव दुर्वचत्वात् इत्याक्षिपति एककर्मकत्वं चेति।
भावनायाः एककर्मकत्वनियमः यः इतः पूर्वं निरूपितः सः नोपपद्यते। यतोहि पूर्वं मूले एक एक एककर्मकत्वभङ्गः एव दोषकताबीजमित्याद्युक्तमासीत्। तत्र एककर्मकत्वनियमः यः भावनायाः पूर्वं युष्माभिर्यः निरूपितः सः अत्र वक्तुं न शक्यते। किमर्थम् एककर्मकत्वस्यैव दुर्वचत्वादित्याक्षेपति एककर्मकत्वञ्च एककर्मकत्वमेव भवता निर्वक्तुं न शक्यते दुर्वचत्वात् इति। किमर्थम् नैककर्मकत्वमिति एकं कर्मत्वं एकं कर्मत्वं यस्याः इत्यर्थ आश्रयणेन इदम् एकं कर्मत्वं यस्याः भावनायाः सा भावना एककर्मत्वका भवति तद्वृत्ति एककर्मत्वकत्वमित्येवम्। एकः कर्मत्वाश्रयः एकं कर्म यस्याः इत्यर्थाश्रयणेनाः एककर्मत्वाश्रयकत्वमिति। कर्मत्वाश्रयः एकः इत्येवम् एकः कर्मत्वाश्रयः एककर्मत्वाश्रयकत्वं नाम कः अर्थः एकमेव कर्म यस्याः वर्तते इत्येवम् अर्थाश्रयणेन द्वितीयः परिष्कारः एककर्मत्वाश्रयकत्वमित्येवम्। एकः कर्मत्वाश्रयः यस्य इत्येवं तत्र वस्तुतः विग्रहः पक्षद्वयेपि दोषमाः सर्वेभ्यः इति सर्वेभ्यो दर्शपूर्णमासो इत्यादि उद्देशतावच्छेदकव्यापकविधेयव्याप्यसमुदायत्वावच्छिन्ने सर्वशब्दश्शक्तः सर्वशब्दस्य उद्देशतावच्छेदकव्यापकविधेयव्याप्यसमुदायत्वावच्छिन्नः सर्वशब्दस्य अर्थः सामान्यतः सर्वान् घटान् अथवा सर्वे घटाः रूपवन्तः इत्येवम् इति निरूप्यते इत्यदि निरूप्यते तर्हि तत्र उद्देशतावच्छेदकः धर्मः घटत्वरूपधर्मः विधेयमस्ति रूपम् अतः तादृश उद्देशतावच्छेदकव्यापक समुदायः उद्देशतावच्छेदकव्यापकं तत्र सामान्यतः यावत्तुपर्याप्तिः इत्याद्युच्यते उद्देशतावच्छेदकव्यापिकाय यावत्तुपर्याप्तिः नाम घटत्वव्यापिकाय यावत्तुपर्याप्तिः विधेयव्याप्य रूपव्याप्या च यावत्तुपर्याप्तिः नाम यत्र यत्र घटत्वं तत्र सर्वत्र घट यावत् त्वं वर्तते इति कृत्वा यावत्तुपर्याप्तिरस्ति इत्येवं वर्तते अनन्तरं पुनः अन्यस्मिन् स्थले रूप यत्र यत्र घटत्वसमनेत यावत्त्वपर्याप्तिरस्ति तत्र तत्र रूपं वर्तते इति कृत्वा रूपव्याप्यं भवति यावत्त्वपर्याप्तिः तादृशयावत्त्वपर्याप्त्यवच्छिन्ने सर्वशब्दस्य शक्तिरस्ति इत्येवं सामान्यतः निरूप्यते अतः उद्देशतावच्छेदकव्यापक विधेयव्याप्य समुदायत्वावच्छिन्ने सर्वशब्दश्शक्तः इत्येवम् अन्यत्र निरूप्यते इति कृत्वा अत्र किं भवति कर्मत्वभेदः अस्ति इत्येवं सामान्यतः सर्वशब्देन सर्वे पदार्थाः तत्र बुध्यन्ते पुत्रादयः बुध्यन्ते तस्मात् कर्मत्वानामपि भेदः भवत्येव इत्येवं लौकिकवाक्यं दर्शयति घटानानय इत्येवं तदनापत्तेः भावनायाः एककर्मकत्वनापत्तेः इति इत्यादौ तदनापत्तेः नाम भावनायाः एककर्मकत्वनापत्तेः तत्र निरुक्तस्थले तत्र पुत्रादिवृत्तिकर्मत्वानामिति पूर्वस्मिन् स्थले कः दोषः इति निरूप्यते सर्वेभ्यो दर्शपूर्णमासो इत्यत्र कः दोषः आसीत् इति विविच्यते तत्र निरुक्तस्थले आद्ये दोषं दर्शयति पुत्रादिवृत्ति इति सर्वेभ्यो दर्शपूर्णमासो इत्यत्र दोषप्रदर्शनार्थं पुत्रादिवृत्ति इत्युक्तम् आदिना घटादेर्ग्रहणं पुत्रादिवृत्तिकर्मत्वानाम् अत्र घटवृत्तिकर्मत्वानां घटादेः नाम घटानानि इति स्थलं ग्राह्यमिति न अन्यत् किञ्चित् सर्वशब्दवाच्यपुत्रपश्वादिरूपकर्मवृत्तीनां घटपदोपस्थापितघटरूपकर्मवृत्तीनां च कर्मत्वानाम् इत्यर्थः वस्तुतः घटान् आनय इत्यस्मिन् स्थले घटवृत्तिकर्मत्वं भिन्नं भिन्नम् इति न भवति एकमेव कर्मत्वम् इति वक्तुं शक्यते तत्र तत्र कर्मत्वभेदः नास्ति सर्वेभ्यो दर्शपूर्णमासौ इत्यस्मिन् स्थले अवच्छेदकभेदेन कर्मत्वस्यापि भेदः पुत्रत्वावच्छिन्नं कर्मत्वमन्यत् पशुत्वावच्छिन्नं कर्मत्वमन्यत् इति भवति अतः घटानानि इत्यस्मिन् स्थले वक्तव्यस्य तथा अपेक्षा नास्ति अस्तु घटपदोपस्थापितघटरूपकर्मवृत्तीनां च कर्मत्वानाम् इत्यपि आदिशब्देन तैः स्वीकृतम् द्वितीये दोषं दर्शयति कर्मत्वाश्रयेति एककर्मत्वाश्रयकत्वमिति पक्षाश्रयते चेत् कः दोषः इति कर्मत्वाश्रयघटादीनाम् इत्येवम्
पुत्रादिवृत्तिकर्मत्वाश्रयाणां पुत्रपशुघटादीनामित्यर्थः। उभयथापि दोषः अस्ति। तत्र कर्मत्वाश्रयीभूताः पुत्रादयः, पुत्रादिवृत्तिकर्मत्वाश्रयीभूताः पुत्रादयः, पुत्रपशुघटादयः ये वर्तन्ते तेषाम् अनेकत्वम् अस्ति इति दत्वा तत्र भङ्गः दोषः भवति इत्येवम् अभिप्रायः। अनेकत्वात् इत्येवम्। तथा च निर्वचनद्वयमिदं न युक्तम् इति भावः। इदं द्वयमपि निर्वचनं न युज्यते। ननु कर्मत्वगतं ननु कर्मत्वगतं कर्मत्वाश्रयगतं वा एकत्वमादाय एककर्मकत्वं भावनायाः न ब्रूमः, किन्तु कर्मतावच्छेदकगत एकत्वमादाय इति चेत् तदपि न युज्यते इत्याह नापीति। कर्मत्वगतमेकत्वं प्रथमतः अत्र एकं कर्मत्वं यस्याः इत्येवम्। अतः प्रथमपरिष्कारे कर्मत्वे एकत्वं, द्वितीयपरिष्कारे कर्मत्वाश्रये एकत्वम् इत्येवं। तद्वयं न वदामः। कर्मत्वगतम् एकत्वं न, कर्मत्वाश्रयगतम् एकत्वम् इत्यपि न इति। तदादाय एककर्मकत्वं भावनायाः न ब्रूमः, वयं तथा न वदामः। किन्तु कर्मतावच्छेदकगतं, कर्मतायाः अवच्छेदकीभूतः यः धर्मः तद्गतमेकत्वमादाय अस्माभिरुच्यते इति चेत् तदपि न युज्यते इत्याह नापीति। नापि एककर्मत्वावच्छेदकगत्वम् इत्येवम्। कर्मतेति एकं कर्मतावच्छेदकं यस्याः इति विग्रहः। कर्मत्वावच्छेदकत्वम् इत्यत्र तथा विग्रहः द्रष्टव्यः। तत्र पुत्रत्वपशुत्वादीनामित्यस्ति निरुक्तस्थले इत्यर्थः। पुत्रत्वे इति पुत्रादिगतकर्मत्वावच्छेदकानां पुत्रत्वपशुत्वादीनामित्यर्थः। पुत्रत्वपशुत्वं पुत्रादिगतकर्मतावच्छेदकीभूतं पुत्रत्वं पशुत्वं सर्वेभ्यो दर्शपूर्णमासम् इत्यस्मिन् स्थले उच्यते। तदपूर्वेति व्रीहीणां तत्तदपूर्वसाधनत्वानामित्यस्ति। तत्र उच्यते व्रीहीणां सिद्धत्वात् स्वरूपेण नैरर्थक्या तद्वारणाय व्रीहिपदं तदपूर्वसाधनपरं। तथा च तत्र कर्मतावच्छेदकम् अपूर्वसाधनत्वं कर्मभेदेन तद्भेदपश्यं भावादनेकत्वम् इति भावः। व्रीहीणां सिद्धरूपत्वमस्ति इति कृत्वा स्वरूपेण उद्देश्यत्वं वक्तुं न शक्यते। तथा सति नैरर्थक्यं स्यात्, विधेः अनर्थकता भवेत्। अतः तद्वारणाय किञ्चित् तत्र अपूर्वसाधनत्वं लक्षणीयमेव भवति। तद्वारणाय व्रीहिपदं तदपूर्वसाधनपरम् इत्येवं तादृश अपूर्वसाधनं तत्र लक्ष्यते। तथा च तत्र कर्मतावच्छेदकम् अपूर्वसाधनत्वं, कर्मतायाः अवच्छेदकीभूतः यः अपूर्वसाधनत्वरूपधर्मः सः कर्मभेदेन भिद्यते एव इत्येवम्। इति वस्तुतः एवं नाभिप्रायः। तत्र यागत्रयः यागाः वर्तन्ते, कर्मभेदेन तद्भेदः इति न। तत्र आग्नेयापूर्वसाधनत्वम्, अग्निशोमीय अपूर्वसाधनत्वम्, ऐन्द्राग्नोत्पत्त्यपूर्वसाधनत्वम् इत्येवं तत्र आग्नेयादयः धर्माः तत्र अपूर्वसाधनत्वप्रविष्टाः वर्तन्ते इति कृत्वा तद्भेदेन आग्नेयोत्पत्त्यादि अपूर्वभेदेन साधनतायाः अपि भेदः अस्ति इत्येवं स्वीकार्यम्। अस्तु, तथा मुक्तमस्ति। अस्तु, अतः तत्रापि दोषः वर्तते एव इत्येवं। न वयं कर्मत्वगतं तदाश्रयगतं तदवच्छेदकगतं वा एकत्वमादाय एककर्मकत्वं ब्रूमः। पूर्वं कर्मत्वगतमेकत्वं प्रथमतः एककर्मत्वकत्वमित्येवम् उक्तमासीत्। तदाश्रयकत्वम् एककर्मत्वाश्रयकत्वमिति द्वितीयम्, एककर्मतावच्छेदकगत्वमिति तृतीयम्। अतः कर्मत्वगतमेकत्वमपि न, आश्रयगतमेकत्वमित्यपि न, कर्मतावच्छेदकगतमेकत्वमित्यपि न, किन्तु कर्मतावच्छेदकधर्मविषयकबोधगतमेकत्वमादाय उच्यते। अतः न कोऽपि दोषः इत्याशयेन तन्निर्वक्ति सिद्धान्तः उच्यते किन्तु इत्येवम्। एकबोधविषय इति एकबोधविषये कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्मवत्वमित्येवम्। एकबोधविषयः कर्मत्वपर्याप्तेर्यदधिकरणम् आश्रयः तदधिकरणतावच्छेदको यो धर्मः, अधिकरणतावच्छेदकः यः धर्मः स एकबोधविषयः अपेक्षते, तद्वत्वम् इत्यर्थः। स च धर्मः एकः अनेको वा इत्यन्यदेतत्। धर्मः एको वा भवतु अनेको वा भवतु सः, परन्तु सः कीदृशः अपेक्षते, एकबोधविषयः अपेक्षते इत्येवम्।
कौस्तुभे अयमंशः प्रतिपादितः इति। तथा च तृतीयाध्याये प्रथमपादे सप्तमे ग्रहिकत्वाधिकरणे अयमंशः उक्तः अस्ति इति। तथा च निरुक्तेषु निरुक्तस्थलेषु च सर्वत्र इति। सर्वत्र नाम सर्वेषु स्थलेषु कर्मत्वपर्याप्ति इति। कर्मत्वपर्याप्त्यधिकरणतावच्छेदकधर्माणाम् इत्येवमस्ति। कर्मत्वपर्याप्तेः यान्यधिकरणानि तत्र पशुव्रीह्यादीनि तदधिकरणतावच्छेदकाः ये धर्माः पुत्रत्व पशुत्व अपूर्वसाधनत्वादिनः तेषामित्यर्थः। एकेन पदेन सर्वव्रीह्यादिपदेन अत्र एतद् मया साहित्यमित्युक्तं पर्याप्त्यधिकरणतावच्छेदकधर्मः साहित्यमिति। साहित्यमित्याद्यपेक्षे पुत्रत्वपशुत्वादिनः अपि अत्र स्वीकर्तुं शक्यते। पुत्रत्वपशुत्वादिनः एकेन एकपदजन्य सर्वपदजन्यबोधविषयीभूताः वर्तन्ते। समूहालम्बनात्मकबोधविषयत्वं तत्र पर्याप्त्यधिकरणतावच्छेदकं तत्तदपूर्वसाधनत्वम् इत्येवम् उच्यते चेदपि ते अपूर्वसाधनत्वादयः अपि व्रीहिपदजन्यबोधविषयीभूताः भवन्त्येव लक्षणया इत्येवम्। अतः समूहालम्बनात्मकस्य बोधस्य नानामुख्यविशेष्यकरूपसमूहालम्बनात्मकबोधस्य इत्येवम्। यत्र अनेके मुख्यविशेष्याः भवन्ति तत्र समूहालम्बनात्मकबोधः इत्युच्यते तादृशम्। अतश्च सत्यामपि सर्वशब्दस्य पुत्रत्वपशुत्वादिना प्रत्येकशक्तौ सत्यपि च सर्वेभ्यो दर्शपूर्णमासु इत्यादौ तत्तदुद्देश्यतावच्छेदकनानात्वे सर्वशब्देन तत्तच्छक्तिभिः सर्वेषां फलानां युगपद्बोधात् एककर्मकत्वोपपत्तिः इति भावः। यद्यपि सर्वशब्दस्य पुत्रत्वपशुत्वादिना प्रत्येकं शक्तिरस्ति तथापि सर्वेभ्यो दर्शपूर्णमास इत्यादि उद्देश्यतावच्छेदकनानात्वमस्ति तथापि सर्वशब्देन तत्तच्छक्तिभिः सर्वेषां फलानां पुत्रपश्वादीनां युगपत् एकबोधविषयत्वम् अस्ति इति कृत्वा एकबोधात् एकेन बोधेन उपस्थितिरस्ति इति कृत्वा एककर्मकत्वम् उपपादयितुं शक्यते इत्येवम् अभिप्रायः द्योतितः अस्ति। तदुत्तरकाले तत्र लक्षणं नाम निर्वचनघटकीभूतं यत् पर्याप्तिपदं तस्य सार्थक्यम् उच्यते। पर्याप्तिपदसार्थक्यम् अध्वर्युयजमानो वाचं यच्छतः इत्यत्र च अध्वर्युत्वयजमानत्वयोः कर्मत्वाधिकरणतावच्छेदकयोः एकबोधविषयत्वाभावात् द्विकर्मकतापत्तिः। अतः पर्याप्ति इति। अध्वर्युयजमानो वाचं यच्छतः इति अस्ति। अध्वर्युयजमानो वाचं यच्छतः तत्र यदा प्रणीताप्रणयनं क्रियते प्रणीताप्रणयनकाले अध्वर्योः यजमानस्य च वाग्यमः भवति इत्येवम्। तत्र कियत्पर्यन्तं वाग्यमनमिति चेत् हविष्कृतेः इति अवघातपर्यन्तं वाग्यमनं भवति इत्येवमस्ति तत्र। अतः प्रणीताः प्रणेष्यन् वाचं यच्छति तां स हविष्कृता विसृजति इत्येवम्। अतः प्रणीताप्रणयेन प्रभृति वाग्यमनं वर्तते। तद् निरूपणार्थम् उक्तम् अध्वर्युयजमानौ वाचं यच्छतः वाग्यमं कुर्वन्ति इत्येवम्। वाग्यमः नाम मौनता इत्येवं चिन्तयितुं शक्यते। कौ वाचं यच्छतः अध्वर्युयजमानो वाचं यच्छतः इत्यत्र अध्वर्युत्वयजमानत्वयोः कर्मत्वाधिकरणतावच्छेदकयोः वस्तुतः अत्र वाग्यमं प्रति अध्वर्युयजमानौ कर्तृत्वेन निर्दिष्टौ। अध्वर्युयजमानौ यच्छतः इति अत्र द्विवचनमस्ति। यजमानौ इत्यत्रापि द्विवचनमस्ति। तेन स्पष्टतया कर्तरिप्रयोगः कर्तृनुरोधेन संख्या इत्येन अध्वर्युयजमानौ इति प्रथमा विभक्तिरस्ति। प्रथमा द्विवचनं वर्तते। अध्वर्युयजमानौ कर्तृत्वेन निर्देशः। अतः अध्वर्युयजमानकर्तृक् वाग्यमनमत्र विधीयते इति भाति। परन्तु अत्र किमुच्यते अध्वर्युत्वयजमानत्वयोः कर्मत्वाधिकरणतावच्छेद अध्वर्युयजमानयोः कर्मत्वं निरूप्यमाणम् अस्ति। इदं कथं घटते इति चेत् तत्र दोषो नास्ति। यद्यपि तत्र अध्वर्युयजमानयोः प्रमाणान्तरेण प्राप्तिर्वर्तते। अध्वर्युयजमानयोः प्रमाणान्तरेण प्राप्तिरस्ति इति कृत्वा तयोः उद्देश्यत्वं स्वीकृत्य तदुद्देशेनैव वाग्यमः यदि विधातुं शक्यते पुनः अध्वर्युयजमानकर्तृक वाग्यमः यदि विधीयेत तर्हि पञ्चमविधिप्रकारः स्यात्। विशिष्टविधानमङ्गीकार्यं तथा सति पञ्चमविधिप्रकारः स्यात्। तदपेक्षे षष्ठः वाचमुद्दिश्य यमः विधीयते नियमः विधीयते इति वा
तर्हि पञ्चमविधिप्रकारः स्यात्। पुनः तत्र वचसः तथा इष्टसाधनत्वम् इत्यादि किञ्चित् नास्ति, अतः तदपि इत्यादि गौरवं भवति। पुनः अध्वर्ययजमानयोः कर्तृसंस्कारः संस्कारः इत्यादि वक्तव्यं भवति। तदपेक्षया अध्वर्ययजमानयोः एव उद्देश्यत्वं स्वीकृत्य निरूपणं कर्तुं शक्यते इत्यभिप्रेत्य प्रथमा वर्तते चेदपि तत्र प्रथमायाः कर्मत्वे लक्षणाम् अङ्गीकृत्य अध्वर्ययजमानोद्देशेन वाग्यमः विधीयते इत्यर्थः मीमांसकैर्निरूप्यते इति स्थितिरस्ति अत्र। अतः परन्तु तत्र कर्मत्व अवच्छेदकीभूतम् अध्वर्युक्तं यजमानत्वमिति भिन्नं भिन्नम् अवच्छेदकमस्ति। तत्र बोधकशब्दोऽपि भिन्नः भिन्नः। अध्वर्युत्वबोधकशब्दः अध्वर्युशब्दः, यजमानत्वबोधकशब्दः यजमानशब्दः, अतः एकबोधविषयत्वमिति वक्तुं न शक्यते इत्येवम् आपत्तिः। इत्यत्र च अध्वर्युत्वयजमानत्वयोः कर्मत्वाधिकरणतावच्छेदक कर्मत्व अधिकरणतावच्छेदकं किम् अध्वर्युत्वं यजमानत्वम् इत्येवं भिन्नं भिन्नम्। एकबोधविषयत्वं नास्ति इति कृत्वा द्विकर्मकतापत्तिः। अध्वर्ययजमानं वाचयच्छतः इत्यस्मिन् स्थले द्विकर्मकत्वम् एवम् आपद्येत इत्येवं स्थितिः। अतः पर्याप्तिः इति दीयते। कर्मत्वपर्याप्त्यधिकरणतावच्छेदकमित्येवम्। कर्मत्वाधिकरणतावच्छेदक धर्मद्वयम् अध्वर्युत्वं यजमानत्वम् इति भिन्नं भिन्नं स्यात् नाम, तथापि कर्मत्वपर्याप्त्यधिकरणतावच्छेदकः धर्मः एकः एव। कः सः इति चेत् तत्र द्वन्द्वोत्तरविभक्त्या अध्वर्ययजमानम् इति द्वन्द्वः समाहारद्वन्द्वः न, इतरेतरयोगद्वन्द्वः अस्ति। अध्वर्यश्च यजमानश्च अध्वर्ययजमानौ तौ अध्वर्ययजमानौ द्वितीय। द्वन्द्वोत्तरविभक्त्या देवतात्वादेः इव कर्मत्वादेरपि व्यासज्यवृत्तित्वावसानः। द्वन्द्वोत्तरविभक्तिः अध्वर्ययजमानौ इति द्वन्द्वोत्तरद्वितीयविभक्तिर्वर्तते इति कृत्वा, यथा अग्निशोमौ इत्यत्र देवतात्वं व्यासज्यवृत्तिः भवति, द्वन्द्वोत्तरकाले अग्निशोमाभ्याम् इत्यादिषु स्थलेषु चतुर्थ्या बुध्यमानं देवतात्वं व्यासज्यवृत्तिः। किमर्थं? द्वन्द्वोत्तरकाले द्वन्द्वोत्तरविभक्त्या श्रूयमाणत्वात्। तद्वदत्रापि द्वन्द्वोत्तरविभक्त्या अत्र कर्मत्वं बुध्यते इति कृत्वा कर्मत्वं व्यासज्यवृत्तिः इति स्वीक्रियते इति कृत्वा तत्पर्याप्त्यधिकरणतावच्छेदकधर्मस्य अध्वर्ययजमान उभयत्वस्य द्वन्द्वजन्य एकबोधविषयत्वेन व्यासज्यवृत्तित्वं चेत् व्यासज्यवृत्तिपदार्थस्य पर्याप्त्यधिकरणतावच्छेदकः धर्मः द्वित्वोभयत्वादरः एव धर्माः उभयत्वादरः धर्माः भवन्ति। प्रकृते अध्वर्ययजमान उभयत्वं तादृशं व्यासज्यवृत्तिधर्मः अस्ति। तादृश उभयत्वरूपधर्मः द्वन्द्वजन्य एकबोधविषयः वर्तते। अध्वर्ययजमानम् इति द्वन्द्वं तज्जन्य एकबोधविषये, नाम उभाभ्यां पदाभ्यां द्वन्द्वस्थले उभाभ्यां पदाभ्यां साहित्यं लक्ष्यते। तादृशद्वन्द्वजन्य एकबोधविषयत्वम् इत्येवं स्वीकृत्य एककर्मकत्वं तादृश पर्याप्त्यधिकरणतावच्छेदक उभयत्वस्य एकपदमिति न एकबोधविषयत्वमस्ति। द्वन्द्वजन्यः यः एकः बोधः तद्विषयत्वम् उभयत्वस्य वर्तते इति कृत्वा एकक्रमकत्वम् अत्रापि उपपादयितुं शक्यते। कदा? पर्याप्ति इति निवेश्यते चेत्, अन्यथा अत्र एकक्रमकत्वं न स्यात् इति अव्याप्तिर्भवेत्। अतः तद्वारणार्थं पर्याप्तिः इति निवेश्यते इति। उपपादितं चेत् कौस्तुभादौ अयम् अंशः निरूपितः एव अस्ति इति। अतः पर्याप्तिपदं तत्र निविष्टम् इति भावः। व्याख्यानं पर्याप्तिनिवेशस्य प्रयोजनाः अध्वर्ययजमानाविति। दर्शपूर्णमासयोः यज्ञं तनिष्यन्तौ अध्वर्ययजमानो वाचयच्छतः यदध्वर्ययजमानो वाचयच्छतः तत् प्रजापतिभूयङ्गतौ यज्ञं तन्वाते तस्मात् प्रणीताः प्रणेष्यन् वाचयच्छति तां स हविष्कृता विसृजति इति श्रुतम्। यज्ञं तनिष्यन्तो विस्तारं कुर्वन्तो अध्वर्ययजमानो वाचयच्छतः वाग्यमं कुर्वन्ति। यदध्वर्ययजमानो वाचयच्छतः तत् प्रजापतिभूयङ्गतौ यज्ञं तन्वाते। अध्वर्ययजमानयोः वाग्यमनेन यज्ञस्य विस्तारो भविष्यति इत्येवं। तस्मात् प्रणीताः प्रणेष्यन्, अतः प्रणीताप्रणयनकाले वाग्यमः कर्तव्यः। तां स हविष्कृता विसृजति, तां वाचं विसृजति। कदा? हविष्कृता नाम हविष्कृतेः इति यदा मन्त्रोच्चारणं भवति तत्काले वाग्विसर्गो भवति इति एवं वेदे दर्शपूर्णमासप्रकरणे श्रुतम्। तत्र अध्वर्ययजमानो वाचयच्छतः इति अध्वर्ययजमानसंस्कारकत्वेन वाग्यमविधिः। अयं विधिः अध्वर्ययजमानो वाचयच्छतः इति विधिः। अध्वर्ययजमानसंस्कारकत्वेन वाग्यमः विधीयते। कथं वाक्यार्थः? वाङ्नियमेन अध्वर्ययजमानो संस्कुर्यादिति तदर्थः विधेरर्थः।
यमधातोः कर्तरि लटि शपि पाघ्राध्मा इत्यादिना तस्य यच्छादेशे यच्छतः इति रूपं। कर्तरि लट् लकारः यच्छतः इति यच्छति यच्छतः इत्येवं शप् विकरणं भवति। पाघ्राध्मा इत्यादिना यच्छादेशो भवति यच्छतः इति रूपं सिद्ध्यति इति। यज्ञं तनिष्यन्तावित्यर्थवादः वाक्यमस्त्वर्थः। यज्ञं तनिष्यन्तु इति वा यदध्वर्यजमानो वाचयच्छतः इत्यादि वा अयं सर्वोऽप्यर्थवादः एव अस्ति इत्येवम्। अयम् एतावानेव विधिभागः अध्वर्यजमानो वाचयच्छतः इति विधिभागः इत्येवम्। यद्यपि अध्वर्ययजमानयोः कर्तृतया गुणत्वेनैव अन्वयः प्रतीयते। अध्वर्ययजमानौ इति वाचयच्छतः इति कर्तरिप्रयोगः एवं प्रथमा अस्ति वस्तुतः। अतः कर्तृतया गुणत्वेनैव अन्वयः प्रतीयते यद्यपि तथापि तस्य प्रयोजनापेक्षायां दृष्टार्थतालाभाय उपस्थितत्वात् तद्वाचकपदान्तरकल्पनया तत्संस्कारकत्वेनैव विधानम्। न तु प्रकरणात् प्रधानमात्राङ्गम् अदृष्टार्थतापत्तेः। तथापि तस्य प्रयोजनाकाङ्क्षायां विधीयमानस्य प्रयोजनाकाङ्क्षा भवति। वाग्यमस्य प्रयोजनाकाङ्क्षायां दृष्टार्थतालाभाय कदा वाग्यमः विधीयमानः वाग्यमः दृष्टार्थो भवति इति चेत् अध्वर्ययजमानयोः संस्कारकत्वपक्षे एव इत्येवम्। अतः दृष्टार्थतालाभाय उपस्थितत्वात् तद्वाचकपदान्तरकल्पनया तत्संस्कारकत्वेनैव विधानं न तु प्रकरणात् प्रधानमात्राङ्गम्। अध्वर्ययजमानयोः कर्तृत्वमस्ति सत्यं तथापि अन्योद्देशेन यागाद्युद्देशेन प्रधानोद्देशेन यदि वाक्यमः विधीयते प्रधानयागोद्देशे यदि वाक्यमः विधीयते तर्हि तत्र अदृष्टार्थता स्यात्। तद्वारणार्थं दृष्टार्थत्वलाभाय कर्तृभूतया उपस्थितयोः तयोः एव किं स्वीक्रियते तद्वाचकपदान्तरकल्पनया उद्देश्यत्वं स्वीक्रियते इत्येवम्। तयोः संस्कारकत्वेनैव कर्तृत्वस्य प्राप्तत्वात् तदंशे अनुवादः। कर्तृत्वांशे अनुवादः इत्यपि वक्तुं शक्यते। किमर्थं तयोः संस्कारः क्रियते चेत् तयोरेव कर्तृत्वं वक्तुं शक्यते इत्येवम्। एवञ्च अध्वर्ययजमानोद्देशेन वाङ्नियमविधानात् तयोः कर्मत्वं तद्वृत्त्योः अध्वर्ययजमानत्वधर्मयोः एकबोधविषयत्वाभावात् भावनायाः एककर्मकत्व असिद्धिः इति शङ्का। अतः पर्याप्तिनिवेशः इत्याशयः। तदेतदाह अध्वर्युत्वयजमानत्वयोरिति एकबोधविषयत्वाभावादिति। एकबोध एकबोधविषयत्वं कर्मत्वाधिकरणतावच्छेदकयोः अध्वर्युत्वयजमानत्वयोः एकबोधविषयत्वाभावात् अध्वर्युत्वेन अध्वर्युपदमभिधत्ते। एवं यजमानपदं यजमानं तत्त्वेन बोधयति यजमानत्वेन न त्वेकम् एकं पदम् उभावभिधत्ते न त्वेकमेकं पदम् उभावभिधत्ते। एकं पदम् उभयमपि बोधयति इति न। अध्वर्युशब्दः अध्वर्युत्वेन अध्वर्यं बोधयति यजमानशब्दः यजमानत्वेन यजमानं बोधयति। अतः एकबोधविषयत्वं नास्ति। अतः एकबोधविषयत्वाभावस्तयोः इति भावः। पर्याप्तिनिवेशे तद्वारणे उपायं दर्शयति तत्रेति। अध्वर्यु यजमानो इत्यत्र अध्वर्ययजमानो वाचयच्छ तत्र नाम अध्वर्ययजमानो वाचयच्छतः इत्यस्मिन् स्थले देवतात्वादेरिव इति द्वन्द्वोत्तरविभक्त्या देवतात्वादेरिव इत्येवमस्ति। आदिना दम्पतिनिष्ठकर्तृत्वस्य ग्रहणम् इदमपि कर्तृत्वं व्यासज्यवृत्तिः इति स्वीक्रियते। अग्निशोम्यं पशुमालभेत इत्यत्र देवतात्वम् अग्निशोमयोः व्यासज्यवृत्तिः तद्वदित्यर्थः। अध्वर्ययजमान उभयत्वं पर्याप्त्यधिकरणतावच्छेदकम् तथा च एकबोधविषयः कर्मत्वपर्याप्त्यधिकरणतावच्छेदकः धर्मः उभयत्वं तच्च उभयोरेव पर्याप्तं न प्रत्येकं तस्य इत्यर्थः इत्येवम्। तस्य एकबोधविषयत्वम् उपपादयति द्वन्द्वजन्य एकबोधविषयत्वेन इत्यस्ति। तद् एकबोधविषयत्वोपपादनार्थम् सर्वं तथा च द्वन्द्वोपात्त उद्देशस्थले द्वन्द्वावगतसाहित्यविशिष्टानाम् अवैयग्र्यसम्पादकवाग्यमकर्मत्वान्वयात् देवतात्ववत् व्यासज्यवृत्तिकर्मत्वावगतेः सत्यपि तदधिकरणानां भेदेन बोधे तेषां पर्याप्तिसम्बन्धेन कर्मत्वाधिकरणत्वाभावात् न एककर्मकत्वभङ्गः इति बोध्यं। द्वन्द्वोपात्त उद्देशस्थलमस्ति इति कृत्वा द्वन्द्वावगतसाहित्यविशिष्टानामेव अवैयग्र्यसम्पादकवाग्यमकर्मत्वान्वयात् वैयग्र्यं मास्तु इत्येतत्। अतः द्वन्द्वावगतसाहित्यविशिष्टानामेव तत्र किं भवति वाग्यमे कर्मत्वम् अवगम्यते।
तत्र दृष्टान्तः देवतात्वाद् व्यासज्यवृत्तिकर्मत्वावगतेः इति कर्मत्वावगतेः इति दृष्टान्तः। सत्यपि तदधिकरणानां भेदेन बोधे अधिकरणानां नाम अध्वर्योः यजमानस्य च भेदेन बोधः अस्ति चेदपि तेषां पर्याप्तसम्बन्धेन कर्मत्वाधिकरणत्वाभावात् केषाम् अध्वर्योः पर्याप्तसम्बन्धेन कर्मत्वाधिकरणत्वं नास्ति यजमानस्य वा पर्याप्तसम्बन्धेन कर्मत्वाधिकरणत्वं नास्ति इति एककर्मकत्वभङ्गः न भवति इति। अतः उभयत्वमादाय एव वक्तव्यं। विस्तरस्तु ग्रहैकत्वाधिकरणकौस्तुभे द्रष्टव्यः इत्येवम्। अतः अत्र पर्याप्तसम्बन्धः पर्याप्तिः इति पदं तदर्थं निवेशितम् इत्येवं दृष्टम्। तदुत्तरकाले विशेषणविशेष्यभावस्थले एककर्मकत्वोपपादनं कथं शुक्लं घटमानि इत्यादिषु स्थलेषु इत्येवं प्रश्नः भवति। तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।